नमस्ते मित्राणि, अद्य अस्माकं सम्भाषणविषयः विरुद्ध आहारः अस्ति। आम्, अयं विषयः अष्टाङ्गहृदयस्य नरक्षाध्यायात् अस्ति। मित्राणि, विरुद्ध आहार किम् इति वदतु कश्चित्। यः आहार देश काल अग्नि वा शरीर प्रकृति न अनुगच्छति सः विरुद्ध आहार उच्यते। अष्टाङ्गहृदये विरुद्धाहारस्य अनेक प्रकाराः वर्णिताः सन्ति। तत्र संयोगो विरुद्ध उदाहरणं क्षीरसः मत्स्यसेवनम्। अद्य काले वयमपि अनेक विरुद्ध आहारान् सेवन्ते। यथा फास्ट फूड, पिझ्झा, बर्गर, शीतलपेयेन सह सेवनम्। उष्णाहारानन्तरं तुरन्तं शीतलपेयस्य सेवनम् अपि कालविरुद्ध अस्ति। एतत् सत्यमस्ति। आगच्छामः महाविद्यालये। विरुद्ध आहारसेवनात् अग्निदौर्बल्यं भवति। ततः आम्लोष उत्पद्यते यः शरीरं दूषयति। अनेन त्वग्दोषा उदररोगाः स्थौल्यं च उत्पद्यन्ते। गुरु आहारे सहन सेवनम्। ऋतुमात्रयामः उचितकाले प्रत्याहारः एव सेवनीयः। ऋतुदेशकालं विचार्य भोजनं कर्तव्यम्। अतः विरुद्ध आहारस्य त्यागः एव स्वस्थजीवनस्य मूलम्। स्वास्थ्यं रक्षितुम् अष्टाङ्गहृदयस्य उपदेशं पालनीयम्। निश्चित आहारः स्वस्थं जीवनम्।